अथ आदित्यहृदयस्तोत्रम्। ततो युद्धः परिश्रान्तं समरे चिन्तया स्थितं रावणं जागृतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतेश्च समागम्य द्रष्टुमप्याकटोरणम् उपागम्य पवित्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतां पूजयस्वा विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणानां लोकान् पाति गभस्तिभिः। एष ब्रह्माश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः। पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वर्णिः प्रजाप्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्य खगः पोषा गभस्तिमान् सुवर्ण सदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदश्वः सहस्रार्चिः सप्त सप्तेर्मरीचिमान् तिमिरोन्मथनशम्भुस्त्वष्ट मार्ताण्ड अंशुमान्। हिरण्यगर्भः शिशिरः स्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः कनवृष्टिरपां मित्रो विन्ध्यवीटीप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः। नम उग्राय वीराय सारङ्गाय नमो नमः ब्रह्मेशानच्युतेशाय सूर्यायदित्यवर्चसे। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः ब्रह्मेशानच्युतेशाय सूर्यायदित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तदैव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागृत्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। ಧನ್ಯವಾದಗಳು.